इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदेहल्यां द्वितीयदिवसे मुख्यसचिवानां चतुर्थ राष्ट्रिय सम्मेलनस्य अध्यक्षत्वं करोति। महाराष्ट्र सर्वकारस्य मन्त्रिमण्डलस्य सम्प्रसारः नागपुरनगरे प्रचलन् अस्ति। केन्द्रीय गृहमन्त्रिणा अमितशाहेन रायपुरे छत्तीसगढ़ आरक्षकदलाय राष्ट्रपति ध्वजप्रदानं कृतं। सहैव माओवादिनः शस्त्रत्यागाय अपि समाह्वाहिताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य सरदार वल्लभभाई पटेल महोदयाय पुण्यतिथेः अवसरे श्रद्धाञ्जलिः समर्पिता। भारतीय ऋतुविज्ञान विभागेन पूर्वानुमानितं यत् अग्रिमेषु 2-3 दिवसेषु देशस्य पश्चिमोत्तरभागे अथ मध्यभागे सामान्यतो प्रचण्डशीतलहर्याः स्थितिः भवितुं शक्यते। अपि च हॉकी क्रीडायाम् अद्य महिलानां कनिष्ठ एशिया चषक स्पर्धायाम् ओमान देशस्य मस्कट नगरे भारतीयदलं चीनदेशस्य दलेन साकं प्रतिस्पर्धां करिष्यति। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदेहल्यां द्वितीय दिवसे मुख्यसचिवानां चतुर्थ राष्ट्रिय सम्मेलनस्य अध्यक्षत्वं करोति। ह्यः अपि प्रधानमन्त्रिणा अस्य सम्मेलनस्य अध्यक्षत्वं कृतमासीत्। शुक्रवासरात् समारभ्यमाणस्य अस्य सम्मेलनस्य उद्देश्यं केन्द्रसर्वकारस्य अथ राज्यसर्वकाराणां सम्बन्धान् सुदृढीकरणम् अथ पारस्परिक सहभागितायां परिवृद्धिः इत्यस्ति। महाराष्ट्रे बहुप्रतीक्षित मन्त्रिमण्डलस्य विस्तारः समभवत्। नागपुरस्य राजभवने सत्तारूढ महायुति सर्वकारस्य विस्तारः जायमानः अस्ति। महाराष्ट्र भाजपा प्रमुखेन चन्द्रशेखर बावनकुले इत्यमुना राज्यसर्वकारे मन्त्रिमण्डलस्य सदस्यत्वेन शपथवचनं स्वीकृतम्। केन्द्रीय गृहमन्त्रिणा अमितशाहेन रायपुरे छत्तीसगढ़ आरक्षकदलाय राष्ट्रपति ध्वजप्रदानं कृतं। सहैव माओवादिनः शस्त्रत्यागाय अपि समाह्वाहिताः। केन्द्रीय गृहमन्त्रिणा अमितशाहेन 26-अधिक-2000 यावत् नक्सल प्रकरणानां निराकरणं भविष्यतीति केन्द्रसर्वकारस्य सङ्कल्पः पुनः संस्थापितः। विगतैकवर्षे उग्रवादस्योपरि नियन्त्रणार्थं तेन छत्तीसगढ़ आरक्षकदलस्य प्रयासाः प्रशंसिताः। छत्तीसगढ़ आरक्षकदलाय राष्ट्रपति ध्वज पुरस्कार वितरणावसरे तेन इदं प्रख्यापितम्। तेन प्रोक्तं यत् विगतेषु कतिपयवर्षेषु छत्तीसगढ़ आरक्षकदलेन नक्सलवादं विरुध्य बहूनि अभियानानि विहितानि। सहैव तेन इदमपि प्रोक्तं यत् देशस्य वीरबलेषु अयम् अन्यतमः वर्तते। श्रीशाहेन कथितं यत् अयं राष्ट्रपतिध्वजः आरक्षकबलानाम् आत्मविश्वासं वर्धिष्यति। मुख्यमन्त्रिणा विष्णुदेव इत्यमुनापि सम्मानप्राप्त्यर्थम् आरक्षकदलाय शुभाशंसनं व्यक्तीकृतम्। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य सरदार वल्लभभाई पटेल महोदयाय पुण्यतिथेः अवसरे तस्मै श्रद्धाञ्जलिः समर्पिता। प्रधानमन्त्रिणा सामाजिकान्तर्जालिक सन्देशमाध्यमेन कथितं यत् सरदार पटेलस्य व्यक्तित्वं कार्याणि च विकसित भारतस्य सङ्कल्पं पूरयितुं देशवासिभ्यः प्रेरणास्रोतांसि सन्ति। गृहमन्त्री अमितशाह अपि सरदार पटेलवर्याय श्रद्धाञ्जलिं समर्पितवान्। भारतस्य लौहपुरुषं संस्मरन् गृहमन्त्री तस्मै एकतायाः प्रतीकत्वेन स्मारितवान्। तेनोदीरितं यत् राष्ट्रिय एकताम् अखण्डतां च परिलक्ष्य तस्य वचनबद्धता एकं भारतं श्रेष्ठं भारतं प्रति मूलाधारः वर्तते। तेन इदमपि प्रोक्तं यत् सरदार पटेलस्य व्यक्तित्वं सर्वदापि देशवासिनां मार्गदर्शनं करिष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। प्रधानमन्त्री श्रीनरेन्द्र मोदी दिसम्बर मासस्य 29 दिनाङ्के आकाशवाण्याः मन की बात इति कार्यक्रमे
जनैः सह स्वविचारान् विनिमयीकरिष्यति। इदं मासिक रेडियो कार्यक्रमस्य 17,100तमं संस्करणं भविष्यति। भवन्तः कार्यक्रमस्यास्य विषये स्वपरामर्शान् 1-800-11-7800 इति दूरभाषसङ्ख्यामाध्यमेन प्रेषयितुं शक्नुवन्ति। आगामिने संस्करणार्थं परामर्शाः अस्य मासस्य 27 दिनाङ्कं यावत् स्वीकरिष्यन्ते। कार्यक्रमस्य प्रसारणम् आकाशवाण्यां, दूरदर्शने, AIR न्यूज़ वेबफलके, न्यूज़ ऑन AIR इति दूरभाषतन्त्रांशे च भविष्यति। एतस्य कार्यक्रमस्य सजीवप्रसारणं AIR न्यूज़ इत्यत्र DD न्यूज़, PMO तथैव सूचना एवं प्रसारण मन्त्रालयस्य YouTube वाहिनीषु भविष्यति। हिंदी प्रसारणानन्तरं क्षेत्रीयभाषासु च अस्य कार्यक्रमस्य प्रसारणमपि भविष्यति। भारते लोकक्षेत्रकमुद्राकोषैः वित्तवर्ष-23-2000 24-2000 सर्वकालिकं सर्वाधिकं च 1,40,000,000 सकलशुद्धलाभम् अर्जितम्। सहैव मुद्राकोषाणां सकलनिष्क्रियपरिसम्पत्ति अनुपातस्य मानमपि अस्मिन् वर्षस्य सितम्बर मासे 3.12% पर्यन्तम् अपचितिः माने 18-2000 मार्च मासे 14.58% आसीत्। एतदर्थम् एषा अपचितिः प्रशंसनीया अस्ति। वित्तमन्त्रालयेन एवमपि संसूचितं यत् लोकक्षेत्रकमुद्राकोषैः स्व अंशधारकाणां कृते गत 3 वर्षेषु 62,000 कोटि रूप्यकाणां लाभांशमपि प्रदत्तम्। वित्तमन्त्रालयः एषा उपलब्धिः प्रशंसितवान् एवम् उक्तवान् यत् उपलब्धिरियं वित्तक्षेत्रस्य लाभस्थितेः सुदृढ पुनरागमनं प्रदर्शयति, या मुद्राकोषाणां परिसम्पत्तेः गुणवत्तायां परिवृद्ध्या आगता अस्ति। भारतीय ऋतुविज्ञानविभागेन पूर्वानुमानितं यत् अग्रिमेषु 2-3 दिवसेषु देशस्य पश्चिमोत्तरभागे अथ मध्यभागे सामान्यतः प्रचण्डशीतलहर्याः स्थितिः भवितुं शक्नोति। ऋतुविज्ञानविभागानुसारम् अद्य एषा शीतलहरी हरियाणा, पंजाब, चंडीगढ़, उत्तरप्रदेश, मध्यप्रदेश, छत्तीसगढ़, उपगंगम पश्चिम बंगाल चेत्येतेषु राज्येषु प्रबला भविष्यति। अथ अग्रिमेषु 2 दिवसेषु जम्मू कश्मीर, लद्दाख, गिलगित, मुजफ्फराबाद चेत्येतेषु स्थानेषु प्रभावशाली भविष्यति। ऋतुविज्ञानविभागेन इतोपि संसूचितं यत् एतेषु 2 दिवसेषु असम, मेघालय, नागालैंड, मणिपुर, मिजोरम, त्रिपुरा चेत्येतेषु राज्येषु अथ उषाकालवेलायां गहनतुषारावरणस्य स्थितिः भवितुं शक्यते। राजधान्यां नवदेहल्यां राष्ट्रियराजधानीक्षेत्रे च रात्रिवेलां सामान्यतो गहनतुषारावरणस्य आशंका अस्ति। ऋतुविज्ञानविभागेन अद्य अंडमान निकोबार द्वीपसमूहे अथ तमिलनाडुराज्ये पुडुचेरी, कराईकल स्थानेषु श्वः अतिवृष्टेः आशंका पूर्वानुमानिता। हॉकी क्रीडायाम् अद्य महिलानां कनिष्ठ एशिया चषक स्पर्धायाम् ओमान देशस्य मस्कट नगरे भारतीयदलं चीनदेशस्य दलेन साकं प्रतिस्पर्धां करिष्यति। एषा स्पर्धा भारतीयसमयानुसारं 8:30 समारप्स्यते। ध्यातव्यमस्ति यत् अस्याः श्रृङ्खलायाः पूर्वभागे चीनदलेन प्रारम्भिकचक्रे भारतदलं 2-1 इत्यस्य अन्तरालेन पराजितम् आसीत्। प्रारम्भिकचक्रे चीनदेशस्य दलेन सर्वाधिक 9 संख्यकैः मानाङ्कैः शीर्षस्थानं प्राप्तम्, अथ गतसंस्करणस्य विजेता भारतदलेन द्वितीयस्थानं प्राप्तम् आसीत्। ब्रिस्बेन नगरे ऑस्ट्रेलिया दलेन बॉर्डर गवास्कर ट्रॉफी इति क्रीडायाः तृतीयनिकषस्पर्धायाः द्वितीयदिवसे भारतं विरुध्य 7 क्रीडकानां हानिपुरस्सरं 5,400 धावनाङ्काः विनिर्मिताः। ट्रेविस हेड इत्यमुना अस्यां स्पर्धायां स्वीयं द्वितीयशतकं विनिर्मितम्। इति वार्ताः।